यत्र्यो अर्हादद्युम्मद्विभाति क्रतुं भञ्जनेषु यत्तित्यच्छवसरुतप्रजात तदस्मासु द्रविणं देहि चित्रम्। यत्र्यो अर्हादद्युम्मद्विभाति क्रतुं भञ्जनेषु यत्तित्यच्छवसरुतप्रजात तदस्मासु द्रविणं देहि चित्रम्। यत्र्यो अर्हादद्युम्मद्विभाति क्रतुं भञ्जनेषु यत्तित्यच्छवसरुतप्रजात तदस्मासु द्रविणं देहि चित्रम्। यत्र्यो अर्हादद्युम्मद्विभाति क्रतुं भञ्जनेषु यत्तित्यच्छवसरुतप्रजात तदस्मासु द्रविणं देहि चित्रम्। यत्र्यो अर्हा
यत्र्यो अर्हादद्युम्मद्विभाति क्रतुं भञ्जनेषु यत्तित्यच्छवसरुतप्रजात तदस्मासु द्रविणं देहि चित्रम् यत्र्यो अर्हादद्युम्मद्विभाति क्रतुं भञ्जनेषु यत्तित्यच्छवसरुतप्रजात तदस्मासु द्रविणं देहि चित्रम् यत्र्यो अर्हादद्युम्मद्विभाति क्रतुं भञ्जनेषु यत्तित्यच्छवसरुतप्रजात तदस्मासु द्रविणं देहि चित्रम् यत्र्यो अर्हादद्युम्मद्विभाति क्रतुं भञ्जनेषु यत्तित्यच्छवसरुतप्रजात तदस्मासु द्रविणं देहि चित्रम् यत्र्यो अर्हादद्युम्मद्विभाति क्रतुं भञ्जनेषु यत्तित्यच्छवसरुतप्रजात तदस्मासु द्रविणं देहि चित्रम् यत्र्यो अर्हादद्युम्मद्विभाति क्रतुं भञ्जनेषु यत्तित्यच्छवसरुतप्रजात तदस्मासु द्रविणं देहि चित्रम् यत्र्यो अर्हादद्युम्मद्विभाति क्रतुं भञ्जनेषु यत्तित्यच्छवसरुतप्रजात तदस्मासु द्रविणं देहि चित्रम् यत्र्यो अर्हादद्युम्मद्विभाति क्रतुं भञ्जनेषु यत्तित्यच्छवसरुतप्रजात तदस्मासु द्रविणं देहि चित्रम् यत्र्यो अर्हादद्युम्मद्विभाति क्रतुं भञ्जनेषु यत्तित्यच्छवसरुतप्रजात तदस्मासु द्रविणं देहि चित्रम् ॐ
छवसरुतप्रजात तदस्मासु द्रविणं देहि चित्रम् ॐ बृहस्पते अति यद्र्यो अर्हादद्युम्मद्विभाति क्रतुं भञ्जनेषु
अति यत्रियो अर्हादद्युम्मद्विभाति क्रतुं भञ्जनेषु यत्तित्यच्छवसरुतप्रजात तदस्मासु द्रविणं देहि चित्रम् यत्रियो अर्हादद्युम्मद्विभाति क्रतुं भञ्जनेषु यत्तित्यच्छवसरुतप्रजात तदस्मासु द्रविणं देहि चित्रम् यत्रियो अर्हादद्युम्मद्विभाति क्रतुं भञ्जनेषु यत्तित्यच्छवसरुतप्रजात तदस्मासु द्रविणं देहि चित्रम् यत्रियो अर्हादद्युम्मद्विभाति क्रतुं भञ्जनेषु यत्तित्यच्छवसरुतप्रजात तदस्मासु द्रविणं देहि चित्रम् यत्रियो अर्हादद्युम्मद्विभाति क्रतुं भञ्जनेषु यत्तित्यच्छवसरुतप्रजात तदस्मासु द्रविणं देहि चित्रम् यत्रियो अर्हादद्युम्मद्विभाति क्रतुं भञ्जनेषु यत्तित्यच्छवसरुतप्रजात तदस्मासु द्रविणं देहि चित्रम् यत्रियो अर्हादद्युम्मद्विभाति क्रतुं भञ्जनेषु यत्तित्यच्छवसरुतप्रजात तदस्मासु द्रविणं देहि चित्रम् यत्रियो अर्हादद्युम्मद्विभाति क्रतुं भञ्जनेषु यत्तित्यच्छवसरुतप्रजात तदस्मासु द्रविणं देहि चित्रम् यत्रियो अर्हादद्युम्मद्विभाति क्रतुं भञ्जनेषु यत्तित्यच्छवसरुतप्रजात तदस्मासु द्रविणं देहि चित्रम्
यत्र्यो अर्हादद्युम्मद्विभाति क्रतुं भञ्जनेषु यत्तित्यच्छवसरुतप्रजात तदस्मासु द्रविणं देहि चित्रम् यत्र्यो अर्हादद्युम्मद्विभाति क्रतुं भञ्जनेषु यत्तित्यच्छवसरुतप्रजात तदस्मासु द्रविणं देहि चित्रम् यत्र्यो अर्हादद्युम्मद्विभाति क्रतुं भञ्जनेषु यत्तित्यच्छवसरुतप्रजात तदस्मासु द्रविणं देहि चित्रम् यत्र्यो अर्हादद्युम्मद्विभाति क्रतुं भञ्जनेषु यत्तित्यच्छवसरुतप्रजात तदस्मासु द्रविणं देहि चित्रम् यत्र्यो अर्हा
यत्र्यो अर्हादद्युम्मद्विभाति क्रतुं भञ्जनेषु यत्तित्यच्छवसरुतप्रजात तदस्मासु द्रविणं देहि चित्रम् यत्र्यो अर्हादद्युम्मद्विभाति क्रतुं भञ्जनेषु यत्तित्यच्छवसरुतप्रजात तदस्मासु द्रविणं देहि चित्रम् यत्र्यो अर्हादद्युम्मद्विभाति क्रतुं भञ्जनेषु यत्तित्यच्छवसरुतप्रजात तदस्मासु द्रविणं देहि चित्रम् यत्र्यो अर्हादद्युम्मद्विभाति क्रतुं भञ्जनेषु यत्तित्यच्छवसरुतप्रजात तदस्मासु द्रविणं देहि चित्रम् यत्र्यो अर्हादद्युम्मद्विभाति क्रतुं भञ्जनेषु यत्तित्यच्छवसरुतप्रजात तदस्मासु द्रविणं देहि चित्रम् यत्र्यो अर्हादद्युम्मद्विभाति क्रतुं भञ्जनेषु यत्तित्यच्छवसरुतप्रजात तदस्मासु द्रविणं देहि चित्रम् यत्र्यो अर्हादद्युम्मद्विभाति क्रतुं भञ्जनेषु यत्तित्यच्छवसरुतप्रजात तदस्मासु द्रविणं देहि चित्रम् यत्र्यो अर्हादद्युम्मद्विभाति क्रतुं भञ्जनेषु यत्तित्यच्छवसरुतप्रजात तदस्मासु द्रविणं देहि चित्रम् यत्र्यो अर्हादद्युम्मद्विभाति क्रतुं भञ्जनेषु यत्तित्यच्छवसरुतप्रजात तदस्मासु द्रविणं देहि चित्रम्
यद्रियो अर्हादद्युम्मद्विभाति क्रतुं भञ्जनेषु यत्तित्यच्छवसरुतप्रजात तदस्मासु द्रविणं देहि चित्रम् यत्रियो अर्हादद्युम्मद्विभाति क्रतुं भञ्जनेषु यत्तित्यच्छवसरुतप्रजात तदस्मासु द्रविणं देहि चित्रम् यत्रियो अर्हादद्युम्मद्विभाति क्रतुं भञ्जनेषु
प्रजात तदस्मासु द्रविणं देहि चित्रम्। ॐ बृहस्पते अति यत्र्यो अर्हादद्युम्मद्विभाति क्रतुं भञ्जनेषु यत्तित्यच्छवसरुतप्रजात तदस्मासु द्रविणं देहि चित्रम्। ॐ बृहस्पते अति यत्र्यो अर्हादद्युम्मद्विभाति क्रतुं भञ्जनेषु यत्तित्यच्छवसरुतप्रजात तदस्मासु द्रविणं देहि चित्रम्। ॐ बृहस्पते अति यत्र्यो अर्हादद्युम्मद्विभाति क्रतुं भञ्जनेषु यत्तित्यच्छवसरुतप्रजात तदस्मासु द्रविणं देहि चित्रम्। ॐ बृहस्पते अति यत्र्यो अर्हादद्युम्मद्विभाति क्रतुं भञ्जनेषु यत्तित्यच्छवसरुतप्रजात तदस्मासु द्रविणं देहि चित्रम्। ॐ बृहस्पते अति यत्र्यो अर्हादद्युम्मद्विभाति क्रतुं भञ्जनेषु यत्तित्यच्छवसरुतप्रजात तदस्मासु द्रविणं देहि चित्रम्। ॐ बृहस्पते अति यत्र्यो अर्हादद्युम्मद्विभाति क्रतुं भञ्जनेषु यत्तित्यच्छवसरुतप्रजात तदस्मासु द्रविणं देहि चित्रम्। ॐ बृहस्पते अति यत्र्यो अर्हादद्युम्मद्विभाति क्रतुं भञ्जनेषु यत्तित्यच्छवसरुतप्रजात तदस्मासु द्रविणं देहि चित्रम्। ॐ बृहस्पते अति यत्र्यो अर्हादद्युम्मद्विभाति क्रतुं भञ्जनेषु यत्तित्यच्छवसरुतप्रजात तदस्मासु द्रविणं देहि चित्रम्। ॐ
यद्रियो अर्हादद्युम्मद्विभाति क्रतुं भञ्जनेषु यत्तित्यच्छवसरुतप्रजात तदस्मासु द्रविणं देहि चित्रम् यत्रियो अर्हादद्युम्मद्विभाति क्रतुं भञ्जनेषु यत्तित्यच्छवसरुतप्रजात तदस्मासु द्रविणं देहि चित्रम् यत्रियो अर्हादद्युम्मद्विभाति क्रतुं भञ्जनेषु यत्तित्यच्छवसरुतप्रजात तदस्मासु द्रविणं देहि चित्रम् यत्रियो अर्हादद्युम्मद्विभाति क्रतुं भञ्जनेषु यत्तित्यच्छवसरुतप्रजात तदस्मासु द्रविणं देहि चित्रम् यत्रियो अर्हादद्युम्मद्विभाति क्रतुं भञ्जनेषु यत्तित्यच्छवसरुतप्रजात तदस्मासु द्रविणं देहि चित्रम् यत्रियो अर्हादद्युम्मद्विभाति क्रतुं भञ्जनेषु यत्तित्यच्छवसरुतप्रजात तदस्मासु द्रविणं देहि चित्रम् यत्रियो अर्हादद्युम्मद्विभाति क्रतुं भञ्जनेषु यत्तित्यच्छवसरुतप्रजात तदस्मासु द्रविणं देहि चित्रम् यत्रियो अर्हादद्युम्मद्विभाति क्रतुं